अथ श्रीमाहेश्वरतन्त्रे द्वात्रिंशं पटलम् पार्वत्युवाच देवेश भगवन् शम्भो भक्तवत्सलधूर्जटे श्रुतोऽयं मे महामन्त्रश्चूडामणिरनुत्तमः यस्य विज्ञानमात्रेण स्वयं शुध्यति वासना अन्येऽपि शुद्धिमायान्ति स्वयं तत्सङ्गिसङ्गतः मन्त्रराजमिमं देव प्राप्नुयात् कः पुमान् यदि भिन्नभिन्नफलैः कर्मपाशजालैर्नियन्त्रितः न स्त्री न पुरुषः कश्चिद् विद्यते नामरूपतः स्त्री प्राप्यमेव तद्ब्रह्म कृष्ण आनन्दविग्रहः भोक्तृभोग्यस्वरूपेण रसश्चेति श्रुतेर्मतम् नात्यन्तं च तयोर्भेदो भेदः स्वाभाविकः प्रभो आलम्बनादिविधुरो रस एव न सिध्यति यद्विना यन्न संसिध्येत्तत्तदेव न चान्यथा तथापि भोक्तृभोग्याभ्याम् भागाभ्याम् क्रीडते निशम् भोग्यभागस्तु तापात्मा भोक्तृभावोऽमृतात्मकः अविनाभावसम्बन्धस्तापस्य च सुखस्य च भोक्तृभोग्यांशयोर्विप्रलम्भस्तापस्य सिद्धये कृष्णस्त्रीणाम् विप्रयोगे यदि तापोदयो भवेत् कृतार्थता तदा जाता न निषेधविधिस्थितौ विप्रयोगे तु विज्ञाते हृदि तापोदयो न चेत् तदा चूडामणिजपात् शीघ्रं सिध्यति नान्यथा तस्माच्चूडामणेर्मन्त्रराजस्य च पुरस्क्रियां वद शम्भो विशेषेण यथायं जीवितो भवेत् त्वद्भागामृतपानेन न तृप्तिर्जायते मम धन्यं मत्कर्णयुगलं ब्रह्मलीलामृतप्लुतम् अद्य मे पितरौ धन्यौ ययोरासमहं सुता प्रसादपात्रं भवतो वदतो ब्रह्मणो रहः धिक्कुलं धिग्धनं तस्य धिग्विद्यां धिग्यशोमलम् न यस्य ब्रह्मचिन्तासु लीनवृत्तिमनो भवेत् आयुर्वर्षशतं लोके तदर्धं निद्रयाहृतं बाल्यवार्धकभावाभ्यां तथा रोगादिपीडनैः व्यर्थयन्ति महामूढा विमुखा ब्रह्मकीर्तने तस्मात् कथय देवेश कथां पापप्रणाशिनीं पुरस्क्रियां विधोपेतां मन्त्रराजस्य शङ्कर यस्य श्रवणमात्रेण मन्त्रसिद्धिः प्रजायते शिव उवाच धन्यासि देवि गिरिजे साधुपृष्ठमिदं रहः यस्य कस्यापि नो वाच्यम् वाच्यं सर्वस्वदायिने लब्ध्वा मन्त्रं गुरोः सम्यक् सेवया च प्रसादतः जपतर्पणहोमाद्यैर्बोधयेन्मन्त्रमुत्तमम् शून्यागारे गिरौ रम्ये तीर्थे चोपाधिवर्जिते उद्याने सिद्धपीठे वा प्रयागे पुष्करेऽथ वा नर्मदायास्तटे वापि विन्ध्याद्रौ वा शुभस्थले जपतो मन्त्रराजानं सिद्धिः शीघ्रं प्रजायते जितेन्द्रियो जितक्रोधो जितचित्तो दृढव्रतः दृढवैराग्यसम्पन्नो देहाहङ्कारवर्जितः
दयालुः सर्वभूतेषु भूतबाधापराङ्मुखः शङ्कातङ्कादिरहितो रागद्वेषविवर्जितः देहगेहादिकां चिन्तां परित्यज्य प्रशान्तधीः मन्त्रध्यानपरो नित्यं लीलाध्यानरतः सदा त्रिधा स्त्रीसङ्गतित्यागात् ध्यानमुद्राधरो निशं मौनी त्रिशमणश्नायी शुचिदेहः सिताम्बरः वर्णाश्रमक्रियायुक्तो विश्वासी ह्यनुसूयकः देवब्राह्मणगो निन्दारहितो लोभवर्जितः एवं विधगुणैर्युक्तः कुर्यान्मन्त्रपुरस्क्रियां मनसा कल्पयेत् क्षेत्रं गमनागमनाय च विकिरेत् सर्षपान् दिक्षु शतधा मन्त्रशोधितान् ज्वलदग्निनिभान् दृष्ट्वा पलायन्ते विनायकाः ततः खादिरकीलांश्च दशदिक्षु खनेत् प्रिये नायान्ति कीलिता विघ्ना दृष्ट्वा क्षेत्रं च कीलितम् न बहिर्गमनं कुर्यात् क्षेत्रमुल्लङ्घ्य मोहतः तमो मात्रात्मकाः केचित् श्रेयसां परिपन्थिनः औदासीन्यं भयं क्रोधं निद्रातन्द्रा विवर्जयेत् दुग्धपानं फलाहारं भिक्षान्नं चापि सेवयेत् कन्दमूलफलैः पत्रैस्तथैवायाचितेन च कल्पयेद्दैहिकीं वृत्तिं यथा नेन्द्रियविक्रिया इन्द्रियाणां विकारे तु मन्त्री शीघ्रं विनश्यति सर्वेषु धर्ममार्गेषु चरतां सिद्धिकाम्यया परिपन्थी न चान्योऽस्ति यथेन्द्रियविकारिता तस्मादिन्द्रियरक्षार्थं सावधानतया चरेत् इन्द्रियाणि मनो देवि नोपेक्ष्याणीति मे मतिः उपेक्षया हता लोका बिभ्रमन्ते विचित्रधा विषयेभ्यो निवृत्तोऽपि जितकाममदोऽपि सन् न करोमीन्द्रियोपेक्षां माया सृष्टिर्विमोहिनी के वा न हता देवि बलिष्ठैरिन्द्रियारिभिः अहल्यायां कृतो जार इन्द्रस्त्रैलोक्यरक्षकः चन्द्रमा गुरुभार्यायां तारायां विनियोजितः बन्धुक्षेत्रे गुरुश्चापि वेदवेदान्तवित्कविः सीतायां रामभार्यायां मद्भक्तोऽपि दशाननः एतेऽन्येऽपि इन्द्रियहतास्तस्मात्तानि न विश्वसेत् तस्मादाहारमाकुञ्च्य जेतव्यानीति मे मतिः धारयेन्नखकेशांश्च वासः प्रक्षालितं भवेत् शयित भूमौ शय्यायां कुशमय्यां निशाशु च वासः प्रक्षालयेद्देवि कटिमुक्तं यदा भवेत् पतितैः कर्मचाण्डालैः जातिचाण्डालकैरपि म्लेच्छान्त्यज शङ्करैश्च न भाषेत जपेत् स्थितः सन्ध्याकाले व्यतिक्रान्ते देहवृत्तिं तु कल्पयेत् न्यूनाधिकं न कुर्वीत जपं देवि दिने दिने नीचसम्भाषणे देवि म्लेच्छसम्भाषणे तथा प्रायश्चित्तं प्रकुर्वीत सहस्रजपसङ्ख्यया
यामार्धेनावशिष्टायां निशिशय्यां परित्यजेत् उदिते च सहस्रांशौ यश्येते निद्रितोऽलसः जपः छिद्रमवाप्नोति सिद्धिर्भवति दूरगा सावधानतया भाव्यं तस्माद्देवि दिने दिने ध्यायेल्लीलां जपश्रान्तो ध्यानश्रान्तः पुनर्जपेत् जपध्यानसमायुक्तः शीघ्रं सिद्ध्यति मन्त्रवित् नैकवासा जपेन्मन्त्रं बहुवस्त्राकुलोऽपि वा तैलताम्बूलपूगादि सर्वभोगान् विवर्जयेत् वाङ्मनः कायकौटिल्यं सर्वथैव परित्यजेत् न वाचोद्भेजयेत् किञ्चिन्नाशुभं कस्य वा स्मरेत् न चक्षुषा निरीक्षेत पशुक्रीडां कदाचन न चेक्षेत स्त्रियं नग्नां न स्पृशेद्यदमङ्गलम् मध्यन्दिनावधि जपेन्मन्त्रराजमनन्यधीः ततः परं तु मनसा ध्यायेल्लीलां समाहितः जपस्यैवं दशांशेन होमं कुर्याद्दिने दिने अथवा लक्षपर्यन्तं जप्त्वा होमं समाचरेत् समाप्तौ वापि जुहुयात् यथा सम्भवमम्बिके प्रत्यक्षरं जपेल्लक्षं श्रद्धावान्नातिचञ्चलः आरब्धे तु जपेद्देवि मन उद्विजतेतराम् चिन्ताशोकभयोद्वेगदुःस्वप्नादि प्रजायते तदा धैर्यं समालम्ब्य स्थिरीकुर्यान्मनोधिया एवं लक्षत्रये जप्ते लीलाध्यानैकचेतसः विघ्नाः सर्वे पलायन्ते पातकानि ज्वलन्ति च निर्विघ्नस्य विपापस्य मनः सम्यक् प्रसीदति मनः प्रसन्ने देवेशि स्वप्ने देवादिदर्शनम् वरार्थं प्रार्थ्यमानोऽपि नैव लुभ्यान्मनः प्रिये पञ्चलक्षजपेद्देवि देवदानवरक्षसाम् अवधृष्यो भवेत् साक्षाज्ज्वलन्निव हुताशनः दशलक्षजपे सिद्धे प्रार्थयन्त्यमराङ्गनाः त्वं स्वामी च वयं दास्योऽनुग्रहाण दयापरः यावद्यास्यसि धामस्वं भित्त्वा ब्रह्माण्डमण्डलम् तावत्त्वं स्वर्गमातिष्ठ यस्माभिः कृतसेवनः तत्रास्ति नन्दनवनं सर्वर्तुगुणमण्डितम् स्वर्धुनी स्वर्णसोपाना रत्नमण्डपमण्डिता हंसकारण्डवाकीर्णा स्वर्णपद्मालिसङ्कुला आहारो यत्र पीयूषं रक्षिता यत्र देवराट् प्रार्थयन्ति देवलोकं क्रतुभिः कर्मकोविदाः तस्मादलङ्कुरु स्वयं स्वर्गं त्रिदशमण्डितम् एवं विलोभ्यमानोऽपि मन्त्री निश्चलमानसः श्रावयेदुत्तरं तासामक्षुब्धो निः कुतूहलः न स्वर्गो नापि नरको न मोक्षो बन्धनं नहि स्वप्ने यथा तथा भाति रोचते न मनां मम तस्माद्यूयं मया प्रोक्ताः प्रयान्तु त्रिदशालयम् श्रुत्वैवं वचनं तस्य निराशाः यान्ति ताः स्त्रियः दश पञ्च च लक्षाणि यदा जप्तो महामनुः तदा सिद्धाः समायान्ति
सिद्धिभिः सह सुन्दरी पातालेषु प्रवेशं च दूरश्रवणदर्शनम् परकाया प्रवेशं च मनः पवनवद्गतिम् पादुकाञ्जनसिद्धिं च रसधातुक्रियां तथा इत्यादिविविधां सिद्धिं दर्शयन्ति न संशयः पूर्वोक्तवचने चोक्ते यान्ति तेनातिपूर्वकं यदा विंशतिलक्षाणि जप्ते चिन्तामणिमनौ स्फुरन्ति सकला विद्याः शास्त्राणि विविधानि च पञ्चविंशतिलक्षाणि जप्ते चिन्तामणौ प्रिये साक्षात् पश्यति देवेशि ब्रह्माण्डमक्षरात्मकं ब्रह्माण्डान्तः प्रविष्टं च विराजं पश्यति प्रिये त्रिंशल्लक्षजपे सिद्धे नारायणमनामयं ध्याने पश्यति देवेशि व्यापकं सर्वतोमुखम् सर्वतः पाणिपादान्तं सर्वतः श्रवणाक्षिमत् अनेकमूर्धमुकुट मनेकाभरणाकुलम् पञ्चत्रिंशन्तु लक्षाणि मन्त्रावर्तनगौरवात् ध्यानं विनापि चक्षुर्भ्यां पश्येन्नारायणं विभुम् चत्वारिंशत्तु लक्षाणि मन्त्र आवर्तयेद् यदा पश्येन्मञ्चे ब्रह्ममये शयानं पुरुषं तदा चत्वारिंशत्तथा चाष्टौ लक्षाणि जपगौरवात् मोहनिद्रावशेषोऽपि पश्येत् ब्रह्मपुरश्रियम् कोटियोजनविस्तीर्णे सुधासिन्धौ सुरेश्वरी रत्नद्वीपे ब्रह्मपुरे नित्यवृन्दावनस्थितिम् मणिमन्दिरमध्यस्थ रत्नसिंहासनस्थितम् स्वामिन्याश्लिष्टवामाङ्गम् सखीमण्डलवेष्टितम् उत्तमं पुरुषं पश्येत् ध्याने साक्षादिव स्वयं ततस्तापो भवेत् तीव्रविरहेण फलात्मकः तदा च नियमाः सर्वे कृता वाप्यकृता अपि समाप्यन्ते महेशानि स्वास्थ्याभावस्वभावतः इत्येवं कथितं देवि यथा तापोदयो भवेत् समासेन महेशानि किं भूयः श्रोतुमिच्छसि इति श्रीमाहेश्वरतन्त्रे उत्तरखण्डे शिवोमासंवादे द्वात्रिंशं पटलम्।